ओम भौमाय नमः। अत श्री ऋणमोचन मंगल ग्रह स्तोत्राम् ओम मंगलो भूमि पुत्रश्च ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये हिपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा अतीवत्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि सक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः ऋण दारिद्र्य दुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यापरे धनदो युवा ॐ भौमाय नमः। अत श्री ऋणमोचन मंगल ग्रह स्तोत्राम् ओम मंगलो भूमि पुत्रश्च ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये हिपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा अतीवत्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि सक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः ऋण दारिद्र्य दुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यापरे धनदो युवा।
ओम भौमाय नमः। अत श्री ऋण मोचन मंगल ग्रह स्तोत्राम ओम। मंगलो भूमि पुत्रश्च ऋण हरता धन प्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येहपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतीवत्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चे सक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्या परे धनदो युवा। ॐ भौमाय नमः। अत श्री ऋणमोचन मंगलग्रह स्तोत्राम ओम। मंगलो भूमिपुत्रश्च ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येहपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतीवत्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चे सक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्या परे धनदो युवा।
ओम भौमाय नमः। अत श्री ऋणमोचन मंगल ग्रह स्तोत्राम् ओम। मंगलो भूमि पुत्रस्य ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येहपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतीवत्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चे सक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्या परे धनदो युवा। ॐ भौमाय नमः। अत श्री ऋणमोचन मंगल ग्रह स्तोत्राम् ओम। मंगलो भूमि पुत्रस्य ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारको महाभागो भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येहपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतीवत्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चे सक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्या परे धनदो युवा।
ओम भौमाय नमः। अत श्री ऋणमोचन मंगल ग्रह स्तोत्राम् ओम। मंगलो भूमि पुत्रस्य ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतीवत्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चे सक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्या परे धनदो युवा। ॐ भौमाय नमः। अत श्री ऋणमोचन मंगल ग्रह स्तोत्राम् ओम। मंगलो भूमि पुत्रस्य ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतीवत्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चे सक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः। ऋण दारिद्र्य दुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्या परे धनदो युवा।
ओम भौमाय नमः। अत श्री ऋणमोचन मंगल ग्रह स्तोत्राम् ओम। मंगलो भूमि पुत्रस्य ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय। ऋणरोगादि दारिद्र्यं ये चान्येऽहिपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतीवत्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चे शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्या परे धनदो युवा। ॐ भौमाय नमः। अत श्री ऋणमोचन मंगलग्रह स्तोत्राम् ॐ। मंगलो भूमिपुत्रस्य ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय। ऋणरोगादि दारिद्र्यं ये चान्येऽहिपमृत्यवः भयक्लेश मनस्तापा नश्यन्तु मम सर्वदा। अतीवत्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चे शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्या परे धनदो युवा।
ओम भौमाय नमः। अत श्री ऋणमोचन मंगल ग्रह स्तोत्राम् ओम। मंगलो भूमि पुत्रस्य ऋणहरता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताशश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रम् अंगारकस्येतत् पठनीयं सदा निर्भिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सला त्वां नमामि ममाशेष नृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतीवत्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चे शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वाम् अस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यापरे धनदो युवा।